सर्वेभ्यो नमो नमः। अहं गायत्री तञ्जपुरनगरम् अधिवसामि। अद्य वयं रामनवमी उत्सवानन्तरम् एकं लघु सम्भाषणम् इति लघुरूपकं प्रदर्शयामः। राम राम गायत्री तव महाविद्यालये रामनवमी उत्सवः कथम् आचरितमासीत्? जानकी भगिनी, अस्माकं महाविद्यालये भव्यः उत्सवः अभवत्। सांस्कृतिककार्यक्रमाः अपि आयोजिताः आसन्। अति उत्तमम्। जानकी भगिनी, तव गृहे उत्सवाचरणं कथम् अभवत्? रामकृपया वयं सर्वे पूजां, रामायणपारायणं, रामकथामृतसार इति प्रेमिकगुरोः ग्रन्थपारायणं, केषाञ्चित् राघवशतककीर्तनानां भजनं च अकुर्मः। अहमपि राघवशतकात् श्रीरामजननकीर्तनम् अगायम्। अहं परमानन्दम् अनुभूतवती। आहा, तत् कीर्तनं दशरथस्य कौशल्याया च भावान् वर्णयति। विशेषतः बालरामस्य सुन्दरं गम्भीरं च मुखं दृष्ट्वा अयोध्यावासिनः हर्षेण अगायन् इत्यपि तत् वर्णयति। आम्, तत् कीर्तनं धर्मनिष्ठा, दुष्टनिग्रहः, शिष्टपरिपालनं, सदैव प्रियदर्शनं, रूपसौन्दर्यं च इति रामस्य कल्याणगुणान् दर्शयति। गायत्री, त्वं जानासि वा, राघवशतकं रामायणस्य कीर्तनरूपग्रन्थ एव। आम् जानामि भगिनि। श्री अन्ना सम्पूर्णरामायणं शतकीर्तनेषु रचितवान्। न केवलं राघवशतकं, गुरुप्रेमिकः गोविन्दशतकं, राधिकाशतकं, राधामाधवशतकं, युगलशतकं, रङ्गशतकं, तीर्थशतकम् इति बहूनि शतकानि अपि अरचयत्। आम् गायत्री, त्वं सत्यमेव वदसि। वृन्दावनमाहात्म्यं, वैष्णवसंहिता, दिव्यदेशवैभवम् इति अनेकान् ग्रन्थान् अपि श्री अण्णा अददात्। गायत्री, यदि त्वं कदापि व्याकुलिता अथवा गृहविरहम् अनुभवसि, तर्हि त्वम् अवश्यं प्रेमिकस्य प्रवचनं शृणु। त्वम् उत्साहिता अपि भवसि। तत् वास्तवमेव भगिनि। अधुना मम स्थितिः सा एव भवति। छात्राणां मध्ये अत्याधिका स्पर्धा अस्ति, अतः अहं कमपि मार्गं न लभे। जानकी भगिनी सत्यमेव वदति। आधुनिकतन्त्रशास्त्रकाले न्यू सिली ट्रेण्ड्स् अपेक्षया तस्य सदुपयोगं किमर्थं वयं न कुर्मः? एते प्रवृत्तिप्रेमिणः संस्कृतमपि न मुञ्चन्ति। एते सिनिमा डयलाग्स् अपि संस्कृते अनुवादं कुर्वन्ति। किं गायत्री, त्वं कथं जानासि? त्वमपि करोषि वा? न न भगिनि, तत् मम न रोचते। मम रुचिः संस्कृतग्रन्थान् पठितुमेव। तद्वारा भगवद्भक्तिः एव मम लक्ष्यम्। अति उत्तमम्। त्वम् आधुनिकवंशजानां कृते अत्यधिक आदर्शः असि। यथा गुरुः तथा भक्ताः। अस्माकं प्रेरणादायकः गुरुः कृष्णप्रेमी महाप्रभुः एव किल? आम्, तदेव परमसत्यम्। जय बोलो श्री प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय। जय राम राम राम। राम।